श्रीमद् रामायणे सुन्दरकाण्डे 11 सर्गः। अवधूय च तां बुद्धिं बभूवावस्थितस्तदा जगाम चापरां चिन्तां सीतां प्रति महाकपिः। न रामेण वियुक्ता सा स्वप्तुमर्हति भामिनी। न भोक्तुं नाप्यलङ्कर्तुं न पानम् उपसेवितुं नान्यं नरमुपस्थातुं सुराणामपि चेश्वरं न हि रामसमः विद्यते दशेष्वपि। अन्येयमिति निश्चित्य पानभूमौ चचारसः। क्रीडितेनापराक्लान्ता गीतेन च तथा पराः वृत्तेन चापराक्लान्ताः पाणविप्रहतास्तदा। मुरजेषु मृदङ्गेषु पीठिकासु च संस्थिताः तदा स्तरणमुख्येषु संविष्टाच्चापरा स्त्रियः। अङ्गनानां सहस्रेण भूषितेन विभूषणैः रूपसंलापशीलेन युक्तगीतार्थभाषिणा देशकालाभियुक्तेन युक्तवाक्याभिधायिना रथाभिरथसंसुप्तं ददर्श हरियूतपः। अन्यत्रापि वरस्त्रीणां रूपसंलापशालिनां सहस्रं युवतीनां तु प्रसुप्तं स ददर्शः। देशकालाभियुक्तं तु युक्तवाक्याभिधायि च तासां मध्ये महाबाहुः शुशुभे राक्षसेश्वरः। वोष्ठे महति मुख्यानां गवां मध्ये यथा वृषः। स राक्षसेन्द्रः शुशुभे ताभिः परिवृतः स्वयं करेणुर्यतारण्ये परिकीर्णो महाद्विपः। सर्वकामैरुपेतां च पाणभूमिं महात्मनः ददर्श कपिशार्दूलः तस्य रक्षपते गृहे। मृगाणां महिषाणां च वराहानां च भागशः तत्र न्यस्तानि मांसानि पाणभूमौ ददर्शसः। रौक्मेषु च विशालेषु भाजनेषु अर्थभक्षितान् ददर्श कपिशार्दूलो मयूरान् कुक्कुटांस्तदा। वराहवाद्रीनसखान् ददिसौ वर्चलायुतान् शल्यान् मृगमयूरां च हनुमान् अन्ववैक्षत। क्रकरान् विविधान् सिद्धान् चकोरान् अर्धभक्षितान् महिषान् एकशल्यां च चाकां च कृतनिष्ठितान् लेह्यान् उच्चावचान् पेयान् भोज्यानि विविधानि च तथाम्ललवणोत्तंसैः विविधैरागषाढवैः हारनूपुरकेयूरैः अभविद्धैर्महाधनैः पाणभाजनविक्षिप्तैः फलैः च विविधैरपि कृतपुष्पोपहारा भूः अधिकं पुष्यति श्रियं। तत्र तत्र च विन्यस्तैः सुश्लिष्टैः शयनासनैः पाणभूमिर्विनावन्यं प्रदीप्तेवोपलक्ष्यते। बहुप्राकारैर्विविधैः वरसंस्कारसंस्कृतैः मांसैः कुशलसंयुक्तैः पाणभूमिगतैः पृथक्। दिव्या प्रसन्ना विविधाः सुराकृतसुरा अपि शर्करासवमाद्वीख पुष्पासवफलासवाः वासचूर्णैश्च विविधैः दृष्टास्तैस्तैः पृथक् पृथक् सन्तता शुशुभे भूमिः माल्यैः च बहुसंस्थितैः हिरण्मयैः च विविधैः
भाजनैः स्फाटिकैरपि जाम्बूनदमयैश्चान्यैः करकैरपि संवृता राजतेषु च कुम्भेषु जाम्बूनदमयेषु च पानश्रेष्ठं तथा भूरि कपिस्तत्र ददर्श सः सोपश्यच्चादकुम्भानि श्रीधोर्मणिमयानि च राजतानि च पूर्णानि भाजनानि महाकपिः क्वचिदर्धावशेषाणि क्वचित् पीतानि सर्वशः क्वचिन्नैव प्रपीतानि पानानि स ददर्शः क्वचित् भक्ष्यां च विविधान् क्वचित् पानानि भागशः क्वचित् अन्नावशेषानि पश्यन् वै विचचारः क्वचित् प्रभिन्नकरकैः क्वचिदालोलितैर्घटैः क्वचित् संवृक्तमाल्यानि मूलानि च फलानि च शयनान्यत्र नारीणां शुभ्राणि बहुधा पुनः परस्परं समाश्लिष्य काचित् सुप्ता वराङ्गनाः काचिच्च वस्त्रं अन्यस्याः स्वपन्द्या परिधाय च आहृत्य चाबला सुप्ता निद्राबलपराजिताः तासामुच्छ्वासवातेन वस्त्रं माल्यं च गात्रजं नात्यर्थं स्पन्दते चित्रं प्राप्य मन्दं इवानिलं चन्दनस्य च शीतस्य शीधोर्मधुरसस्य च विविधस्य च माल्यस्य धूपस्य विविधस्य च बहुधा मारुतस्तत्र गन्धं विविधमुद्वहन् रसानां चन्दनानां च धूपानां चैव मूर्छितः प्रभवौ सुरभिर्गन्धो विमाने पुष्पके तदा श्यामावदास्तास्तत्रान्याः काचित् कृष्णावराङ्गनाः काचित् काञ्चनवर्णाङ्ग्यः प्रमदा राक्षसालये तासां निद्रावशत्वाच्च मदनेन च मूर्छितं पद्मिनीनां प्रसुप्तानां रूपमासीत् यथैव हि एवं सर्वम् अशेषेण रावणान्तःपुरं कपिः ददर्श सुमहातेजा न ददर्श स जानकीं निरीक्षमाणस्य तदा तास्त्रियः स महाकपिः जगाम महतीं चिन्तां धर्मसाध्वसशङ्गितः परदारवरोधस्य प्रसुप्तस्य निरीक्षणम् इदं खलु ममात्यर्थं धर्मलोपं करिष्यति न हि मे परदाराणां दृष्टिर्विषयवर्तिनी अयं चात्र मया दृष्टः परदारपरिग्रहः तस्य भ्रातुरभूच्छिन्ता पुनरन्यामनस्विनः निश्चिदैकान्तचित्तस्य कार्यनिश्चयदर्शिनी कामं दृष्टा मया सर्वा विश्वस्ता रावणस्त्रियः न हि मे मनसः किञ्चित् वैकृत्यम् उपपद्यते मनो हि हेतुः सर्वेषाम् इन्द्रियाणां प्रवर्तने शुभाशुभास्वस्थासु तच्च मे सुव्यवस्थितं नान्यत्र च मया शक्या वैदेही परिमार्गितुं श्रियो हि स्त्रीषु दृश्यन्ते सर्वथा परिमार्गणे यस्य सत्त्वस्य या योनिः तस्यां तत्परिमृग्यते न शक्या प्रमदा नष्टा मृगीषु परिमार्गितुं तदिदं मार्गितं तावत् शुद्धेन मनसा मया रावणान्तःपुरं सर्वं दृश्यते न च जानकी देवगन्धर्वकन्याश्च नागकन्याश्च वीर्यवान् अवेक्षमानो हनुमान् नैवापश्यत जानकीं तामपश्यन् कपिस्तत्र पश्यं चान्यावरस्त्रियः
अपक्रम्य तदा वीरः प्रत्यातुम् उपचक्रमे स भूयस्तु परं श्रीमान् मारुतिर्यत्नमास्थितः आपानभूमिम् उत्सृज्य तां विचेतुं प्रचक्रमे। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 11 सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।